वेदवित् अधश्चोर्ध्वं प्रसृतास्य शाखा गुणप्रवृत्ता विषयप्रवाला अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तदुपलभ्यते नन्तो न चाप्तिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरुद्धमूलम् असङ्गशस्त्रेण धृतेन चित्वा न रूपदं तत्परिमा निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवर्तकामा द्वन्द्वैर्विमुक्ता सुपगुक्तसंज्ञे गच्छन्त्यमूढा पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूता सनातनः मनसस्तानीन्द्रियाणि प्रकृतिस्थानि कष्यति शरीरं यतवाप्नोति यच्चापि उक्रामतीश्वरः गृहीत्वैत्वानि संयाति वायोर्गन्धान् निवाशयात् सूत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठायान् मनश्शायान् विषयानुपसेवते उक्रामन्तां स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मनं विस्थितं यतन्तोऽपि प्रतात्मनो नैनं पश्यन्ति देशतः यदादित्यगतं तेजो जगद्भाषयते अखिलं यच्चन्द्रसमयच्चाग्नो तद्देजो विधिमामकं गामाविश्य भूतानि धारयाम्यमोजसा पुष्णामि शशदी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचामि अन्नं चतुर्विधं सर्वस्य चाहं सन्निविष्टो मतस्मृतिर्ज्ञानम् अपोहनं च वेदेषु सर्वेद अहं वेदवेद्यो वेदान्तकृद्वेदविदेव चाहं द्वैविमु पुरुषावलोके शरक्षाक्षर एव च शरक्षर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्तु अन्यः परमात्मेनोदारः यो लोकत्रयमाविश्य बिभर्त्य व्ययमीश्वर यस्माक्षराक्षतितोऽहम् अक्षर अपि चोत्तमम् अतोऽस्मि लोके वेदे स प्रतिदात् पुरुषोत्तमं यो मामेव मासो मूढो जानान्ति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदं युक्ता मया नघ एतद् बुद्धिमान् स्यात् कृतकृत्यश्च भारत।